अथ पञ्चषष्टितमः सर्गः। तप्यमानं तदा रामं सीताकरणकर्षितं लोकानामभवेयुक्तं संवर्तकमिवानरं वीक्षमाणं तनुक्सज्जं निःश्वसन्तं पुनः पुनः दग्धकामं जगत्सर्वं युगान्ते च यथाहरम् अदृष्टपूर्वं संक्रुद्धं दृष्ट्वा रामं स लक्ष्मणः अब्रवीत् प्राञ्जलिर्वाक्यं मुखेन परिशुष्यता पुरा भूत्वा मृदुर्दान्तः सर्वभूतहिते रतः न क्रोधवशमापन्नः प्रकृतिं गातुमर्हसि चन्द्रे लक्ष्मिः प्रभा सूर्ये गतिर्वायौ भुवि क्षमा एतत्तु नियतं सर्वं त्वयि चानुत्तमं यशः एकस्य नापराधीन लोकान् हन्तुमिकार्हसि न तु जानामि कस्यायं भग्नः सङ्क्रामिको रथः केन वा कस्य वा केतुः सायुधः सपरिश्चतः कुरनीमिक्षतश्चायं सिक्तो रुधिरबिन्दुभिः देशो निर्वृत्तसङ्क्रामः सुखो रक्पार्थिवात्मजा एकस्य तु विमर्थोऽयं न द्वयोर्वदतां वरा न हि वृत्तं हि पश्यामि बलस्य महतः पथम् नैकस्य तु कृते लोकान् विनाशयितुमर्हसि युक्तदण्डा किं मृधवक् प्रशान्ता वसुधाधिपाः सदा त्वं सर्वभूतानां शरण्यक् परमा गतिः कोनुदारप्रणासं ते साधु मन्येत राघवा सरितः सागराः सेनादेवगन्धर्वदानवाः नालं ते विप्रियं कर्तुं दीक्षितस्यैव साधवः येन राजन् कृता सीता तमन्वेषितुमर्हसि मद्वितीयो धनुष्पाणिः सहायैः परमर्षिभिः समुद्रं च विचेष्यामः पर्वतांश्च वनानि च गुहाश्च विविधा घोरा नदीः पद्मवनानि च दीपगन्धर्वलोकांश्च विचेष्यामः समाहिताः यावन्नाधिगमिष्यामस्तव भार्यापकारिणां न चेष्टां न प्रधास्यन्ति पत्नीं ते त्रिदशेश्वराः कोसलेन्द्र ततः पश्चात् प्राप्तकालं करिष्यसि सीतेन साम्ना विनयेन सीतां नयेन न प्राप्स्यसि चेन्नरेन्द्र ततः समुत्सादय हेमपुङ्खैर्महेन्द्रवज्रप्रतिमैः सरौघैः इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे पञ्चषष्टितमः सर्गः।